नियतिकृतनियमरहिताम् आह्लादैकमयीमनन्यपरतन्त्रां तन्त्राम् नवरसरुचिरां नवरसरुचिरां निर्मितिमादधती निर्मितिमदधती भारती। भारती कवेर्जयति। तत्र काव्यप्रकाशस्य पाठक्रमे एतावता प्रथमोल्लासस्य पाठः समाप्तिं गच्छति। यत्र चित्रकाव्यस्य लक्षणं वेदधानः आचार्य मम्मटः द्विधा चित्रकाव्यं निरूपयति। एकं तादृशं चित्रकाव्यं यत्र शब्दकृतं चमत् प्राधान्यं भवति। अपरं तादृशं यत्र वाच्यकृतं सौष्ठवं भवति, परन्तु तत्र व्यङ्ग्यार्थः स्फुटप्रतीतिविषयो न भवति। व्यङ्ग्यार्थ एव न भवति इति वक्तुं न योग्यम्, अपि तु तत् कथं व्यवहरणीयं। योग्यो। व्यङ्ग्यार्थः स्फुटप्रतीतियोग्यः न भवति। तत्रैव अस्माकं पाठः आसीत्। तो अन्ते अस्माकं पाठस्य समाप्तिर्जाता अस्य पद्यस्य। सा मन्दाकिनी अस्माकं मन्दताम् मन्दतां भिद्यात्, या तथा स्वच्छन्दोच्छल इत्यादि हर्षविहित विहितस्नानान्निका अस्ति। पुनः उद्यदुदार दर्दुरदरी दीर्घा दरिद्रद्रुम द्रोहोद्रेकमहूर्विमेदुरमता पूर्णिमे अस्ति। दुर्मदा अस्ति। सा मन्दाकिनी अस्माकं मन्दताम् अह्नाय विद्या। अर्थात् झटिति शीघ्रं यथा स्यात् तथा भिद्यात्। अस्तु, हम्म। एवमत्र अर्थः अस्ति। तर्हि अत्र वयं यदि पश्यामः, तर्हि अत्र वृत्त्यनुप्रासस्यैव अलङ्कारस्य शब्दालङ्कारस्य प्राधान्यं श्रूयते दृश्यते च। अस्तु, हम्म। हाँ। अत्र कथमपि कस्यापि व्यङ्ग्यार्थस्य स्पर्शः अप्राधान्यतया प्राधान्यतया वा न भवति। यदि कश्चित् एवं शङ्कते यद् अत्र तु गङ्गाविषयिणी कविगता रतिः काचिद् व्यज्यते तेन अत्र भावध्वनिः, यदि एवं वक्तुं कश्चित् प्रारभेत वादी, तदा तत्प्रति समाधेयं यत् यदि तादृशः व्यङ्ग्यार्थः अत्र उल्लसति अपि तत्र कवेः तात्पर्यं नास्ति इति कृत्वा कवेस्तात्पर्याभावात् तादृशव्यङ्ग्यं अस्फुटं व्यङ्ग्यमादाय ध्वनिकाव्यव्यवहारः अस्मिन् चित्रकाव्ये भवितुं नार्हति इत्येव उत्तरं भवति। अस्तु, तदेव तत्र न कवेस्तात्पर्यम् इति तत्र प्रदीपटीकायाम् अस्ति। गोविन्दचक्रस्य अनुप्रासमात्र एव तस्य संरम्भात्, अर्थात् अनुप्रासालङ्कारे एव कवेः तात्पर्यमस्ति, न तु भावध्वनौ। अतः तथा वक्तुं न शक्यते। अस्तु, इदानीं वाच्यचित्रस्य अर्थात् अर्थजन्यचमत्कृति बहुलं काव्यम् इदानीं प्रस्तूयते। विनिर्गतं मानदमात्ममन्दिरात् मन्दिरात् भवत्युपसृत्य यदृच्छया प्रियम् ससम्भ्रमेन्द्रकृतपातितार्गला निमीलिताक्षैव वियामरावती। अत्र कश्चित् हयग्रीव नामा अस्ति असुरः। सः स्वभवनात् इदानीं निष्क्रामति, बहिर्गच्छति। तादृशं स्वभवनात् निष्क्रान्तं तं श्रुत्वा इन्द्रः तस्मात्
बिभेति इति कश्चित् अस्ति वृत्तान्तः। अस्तु, तो इन्द्रस्य स्थितिः कथं जायते, यतोहि इन्द्रः तस्मात् बिभेति इति कृत्वा भयाकृतिः इन्द्रस्य अत्र विषयीक्रियते। तदुच्यते मानदम् आत्ममन्दिरात् विनिर्गतम् उपश्रुत्य। हाँ, मानदम् अर्थात मानं ददाति, शत्रूणां मानं ददाति इति मानदः नाम उभयव्युत्पत्त्या अयं शब्दः निष्पादयितुं योग्यः। मानं दियति खण्डयति अर्थात परेषां शत्रूणां मानं यः दियति खण्डयति सः मानदः, और मित्रेभ्यः मानं ददाति इति मानदः इति उभयथा अस्य पदस्य निष्पत्तिः भवितुमर्हा। तो मानदम् आत्ममंदिरात् विनिर्गतम् श्रुत्वा, उस मानद व्यक्ति को अपने भवन से निकला हुआ सुनकर, बश्रुत्य श्रुतिरपि साक्षात् नास्ति, यत् कश्चिदागत्य दूतस्य दूतः इंद्राय अवादीत् यत् सः आत्ममन्दिरात् विनिर्गतः इति। कश्चित् तस्य दूतः हयग्रीवस्य इन्द्रमागत्य न न्यवेदयत्, अपितु कर्णोपकरणेन अयं श्रुतवान्। बोलते हैं ना, बात कैसे आगे बढ़ती है तो एक मुंह से दूसरे कान में जाती है, उसके से दूसरे व्यक्ति के पास। ऐसे जहां पर उसको बोलते हैं कर्णोपकर्णिका, तो कर्णोपकर्णिकया अयं श्रुतवान्, अतः अत्र कवि प्रयुङ्क्ते उपश्रुत्य इति। हाँ, साक्षात नहीं सुना इसने जो उसको डर लगना चाहिए था, इसने तो चलते फिरती बात सुनी कि हयग्रीव जो है वो अपने घर से निकल गया है। और निकला कैसे है? यदृच्छया न तो युयुत्सया, इंद्रेण सह मया योद्धव्यम् इति युयुत्सा नास्ति हयग्रीवस्य। यदृच्छया, यया कयापि इच्छया सह अटितुम् आत्ममन्दिरात् बहिरागच्छति। एतादृशं भ्रमणेच्छया वा विहारेच्छया अथवा सामान्य जिगमिषया आत्ममन्दिरात् विनिर्गतं हयग्रीवाख्यं तं यं मानदम् उपश्रुत्य इंद्रनगरी अमरावती यास्ति। शृण्वन्ति वा भवन्तः? अस्तु, सा अमरावती इंद्रनगरी भिया, भयेन, भीः भयम्। अस्तु, भी इति शब्दः अस्ति, तत् तृतीयायाः एकवचने भिया इति रूपं भवति। अस्तु, तो भिया अर्थात् भयेन किं भूता जाता, तदा उच्यते निमीलिताक्षीव भवति। अस्तु, भवति इति पद्यस्य पूर्वार्धे सन्धौ उपन्यस्तं क्रियापदम् अस्ति, तत्र पश्यन्तु, मन्दिरात् भवत्युपश्रुत्य इत्यादिकं तु भवति। तो अमरावती भिया निमीलिताक्षीव भवति। तर्हि किं कृतवान् अयम् इन्द्रः? किं कृतवान्? यदा असौ अश्रौसीत् यत् मम नगरीं प्रति कदाचित् आगन्तुं शक्ष्यति हयग्रीवः, अतः भयेन ससंभ्रमेन्द्र, है ना, संभ्रमेण सहितः यः इंद्रः अस्ति, तेन द्रुतं पातिता अर्गला यस्य, अर्गला नाम कपाटद्वयं भवति खलु द्वारस्य, तत् कपाटद्वयस्य योजनाय एकः काष्ठविशेषः भवति। सः काष्ठविशेषः अर्गला पदेन उच्यते, इसको हिंदी में बोलते हैं कुंडी, है ना।
स एव पदार्थः तत्र अर्गला शब्देन उच्यते। अस्तु। तो इन्द्रः यदा श्रुतवान् कि मम शत्रुः हयग्रीवः इदानीम् आत्ममन्दिरात् असौ न जानाति, सः अमरावतीमागमिष्यति, कुत्र गमिष्यति इति न जानाति इन्द्रः, सः अत्र आगच्छन्नपि युयुत्सया आगच्छति अथवा व्यवजिहीर्षया आगच्छति, व्यवहर्तुम् आगच्छति इति किमपि न जानाति। हा? श्रवणम् अपि अस्य साक्षान्नास्ति। यथा अहं वदामि पार्थस्य विषये किञ्चित्, तदा पार्थः अत्र शृणोति। तो इयं साक्षात् श्रुतिरस्ति। अहं प्रतीकाय वदामि, प्रतीकः अन्याय वदति, सः अन्यः जनः पार्थाय वदति, तदा इयं या श्रुतिरस्ति मम पार्थविषयिणी श्रुतिः कथनं यदस्ति तत् कथनं साक्षान्नास्ति। अतः एतादृशी कथने न विश्वसनीयम् अस्माभिः। बोलते हैं ना, साक्षात जो बात कही जाए उसी पर विश्वास करना चाहिए, उपश्रुति पर विश्वास नहीं करना चाहिए। भैया वो तुम्हारे बारे में ऐसा कह रहा था, जा करके उसको उल्टा सीधा बोल दिया, ऐसा नहीं करना चाहिए। पहले परीक्षा करनी चाहिए कि ये जो वक्ता है वो प्रामाणिक है कि नहीं। वक्तुः प्रामाण्यम आदौ निश्चयम्। अस्तु। यदा वक्ता प्रामाणिकः, तस्य तस्य वचने प्रामाण्यं गृह्यते, तदा तत्र उद्यमः कर्तव्यो भवति। इन्द्रः तथा न विचारितवान्। तावत् भयमस्ति हयग्रीवस्य इन्द्रे यत् सः इदमपि न विचारितवान् यत् इयं श्रुतिस्तु साक्षात् नास्ति मम, इदं तु कश्चित् ममैव जनः मामागत्य कथयति, तेन कुतः श्रुतम्। तो एवं उपश्रुत्यापि श्रुत्वा अयम् इन्द्रः संभ्रमेण, संभ्रमो नाम यदा अस्माकं किञ्चित् दायित्वम् अस्मासु अस्ति, तस्य दायित्वस्य अस्माभिः निर्वाहः यथा कालं न कृतः। अस्तु। पुनः कश्चित् अस्मान् स्मारयति, भोः गुरुः त्वाम् एतत् कार्यं कर्तुम् आदिशत्, भवांश्च एतत् कार्यं नाकरोत्, तदा कथं वयं व्यवहारं कुर्मः। अरे अरे ये क्या हो गया, चलो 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 चलो। एवं कुर्मः, वयं शीघ्रतां कुर्मः। वस्त्रमपि न पश्यामः, कीदृशं वस्त्रमस्ति, कथमस्ति। पुनः भवतां पाठशालायां तु सोपानानि महन्ति सन्ति। तीसरी मंजिल से पहली पे आना, पहली से तीसरी पे जाना। हाँ, कितनी जल्दी थी, मतलब कितनी व्यग्रता कितनी उत्पन्न हो जाती है, उसी को बोलते हैं संभ्रम। तो ऐसे ही जैसे इंद्र ने सुना कि हयग्रीव अपने घर से निकल गया है, भाग करके, हाँ, जैसे बैठा था ना वैसे ही भाग करके गया और जाकर के अपने जो नगरी है ना, उसका जो मेन गेटबंद कॉलोनी है बहुत अच्छी, तो जा करके गेट को बंद कर दिया। अमरावती नामा नगरी, हाँ, वारित कपाटा संपन्ना, इसके दो द्वारों को बंद कर दिया। और द्वार जब बंद किए ना, तो अर्गला जो होती है, बताया ना, दो किवाड़ों के मध्य में जो एक लकड़ी की बड़ी कुंडी होती है उसको अर्गला बोलते हैं। सा तत्र गुर्जरभाषायां वयम् आङ्कड्यो आंकड़ी, एवं वदामः। सत्यम्। आङ्कड्यो। अस्माकं हाँ, तत्र कुण्डी इति शब्दः हिन्द्यां प्रयुक्तो भवति, संस्कृते अर्गला। हाँ, एवं तर्हि ससंभ्रमेण द्रुतपातितार्गला, संभ्रमपूर्वकम् इन्द्रेण द्रुतम् अर्थात् झटिति। इन्द्रः तत्र कालं न अयापयत्, झटिति अर्गलां कृतवान्, है ना। तो द्रुतं पातिता अर्गला यस्याः, सा ससंभ्रमेण द्रुतपातितार्गला का अमरावती। अमरावती। बहुव्रीहि समासः अस्ति खलु। सा अमरावती एवं भूता अमरावती निमीलिताक्षीव जाता।
अभी देखिए क्या होगा, यदि किसी नगरी का द्वार बंद किए जाएं। अब आप देखिए, दोनों द्वार पहले खुले थे और उनको बंद किया जा रहा है, तो ऐसी उत्प्रेक्षा कर रहा है कवि कि मानो ऐसा लग रहा है कि यथा काचित रमणी निमीलिताक्षी भवती। हाँ, अक्षिणी निमीलयति, आंखों को बंद करती है। तो आंखों के बंद करने में भी तो ऊर्ध्व जो है, जिसको हम पलक बोलते हैं, वो है ना, पक्ष्म उसको बोलते हैं संस्कृत में। ऊर्ध्व पक्ष्म अधर जो है उससे स्पर्श करता है ना। तो ऐसा हम्म लगता है, वो नगरी में भी ऐसा लग रहा है, जब दो किवाड़ों को बंद किया तो ऐसा लग रहा है कि अमरावती रूपा जो नायिका है, उसने मानो अपनी आंखों को बंद कर लिया हो। है ना, उत्प्रेक्षा अलंकार है यह, संभावना हम्म कर रहा है कवि। तत्र किं भवति, अयं स्वभावः अस्ति, अस्तु वनितानां स्त्रीणां, यद यदा भयम् उपतिष्ठति, हाँ, तासां पुरतः, तदा बहव्यः स्त्रियः अक्षिणी निमील्य तिष्ठन्ति। है ना, आंखों को बंद कर लेती हैं स्त्रियां। बहुत्र चलचित्रादिषु वयं पश्यामः, इयं प्रकृतिरस्ति। हाँ, काचित् भवति, हाँ, साहसं दर्शयन्ती झांसी की रानी के समान, सा तथा न करोति, परंतु मोटा भागना स्त्रियों एम करे छे। हाँ, यद भयम भये उपतिष्ठति सति, सा निमीलिताक्षी भवति, अपनी आंखों को बंद कर लेती है। तो मानो ऐसा लग रहा है कि इयमपि अमरावती, अमरावती रूपा काचिद रमणी निमीलिताक्षीव संपन्ना, निमीलिताक्षीव भवति। तो अत्र उत्प्रेक्षालंकारः कश्चिदस्ति। अस्तु, हम्म तो अत्रापि सा एव स्थितिः, यदत्रापि किमपि व्यङ्ग्यं त्रिविधं यदस्ति काव्ये स्वीकृतं, तेषु अन्यतमं किमपि व्यङ्ग्यम् अत्र नास्ति, येन व्यङ्ग्यकृतं सौष्ठवम् अत्र नास्ति। नास्ति नाम स्फुटं नास्ति, अत्यन्तः भावः अस्ति इति न वक्तुं शक्यते। यतोहि मम्मटाचार्यः स्वयम् अव्यङ्ग्यम् इति पदं विमृशन् वृत्तौ किं लिखति, अस्फुट स्फुट प्रतीयमानार्थरहितम्। अतः व्यङ्ग्या व्यङ्ग्यात्यन्ताभावं मम्मटाचार्यः न वदति, अपि तु व्यङ्ग्यस्य स्फुट प्रतीयमानार्थराहित्यं सः लक्षण घटकी करोति चित्रकाव्यस्य। अस्तु, तो यहाँ पर हम्म अगर होगा भी व्यंग्यार्थ, तो वह स्पष्ट नहीं है। वो स्पष्ट क्यों नहीं है, क्योंकि यहाँ पर वाच्य जो उत्प्रेक्षालंकार है, उसी से चमत्कार हो रहा है। अस्तु, अतः वाच्येनैव अर्थेन अत्र चमत्कारः जायते। अतः अत्र वर्तमानोऽपि कश्चित् व्यङ्ग्यार्थः स्फुटः न भवति इति कृत्वा इदं काव्यं चित्रकाव्यमिति व्यपदेशः साधीयान्। अस्तु, पश्यन्तु अत्र टीकायां पश्यन्तु, अत्र उत्प्रेक्षार्थालङ्कार इति प्राञ्चः उदाहरन्ति, परन्तु रसादौ कथं तात्पर्यविरहः, अस्फुट अस्फुटतरत्वं वा तत्र ज्ञायते, हयग्रीवस्य वर्णनीयतया तत्प्रभावस्य स्फुटं प्रतीतेः। हयग्रीवस्य अत्र वर्णनम् अस्ति, अतः हयग्रीव निष्ठः उत्साहः अत्र व्यज्यते। कथमत्र वीररसः नास्ति इति कश्चित् वादी वदति। यहाँ पर क्यों आप वो नहीं मानते? हाँ, हयग्रीव नामक जो नायक है ना यहाँ पर, तो उसका यहाँ पर उत्साह व्यंग्य हो रहा है, इंद्र आलंबनक उत्साह व्यंग्य हो रहा है, तो वीर रस मानिए, रसादि ध्वनि मानिए व्यंग्य यहाँ पर। तो अंतिम में देखिए, तन रूपका रूपकम अर्थालंकार है ना, तन्मात्रे तात्पर्यं न तु रसादौ, तथैव अत्रापि अस्मिन् पद्येऽपि उत्प्रेक्षालंकारे एव कवेस्तात्पर्यं न तथा वीररसध्वनौ। अतः कवेस्तात्पर्याभावात् अत्र वर्तमानोऽपि वीररसध्वनिः अस्य काव्यस्य ध्वनिकाव्यहेतुतां न प्राप्नोति। अतः
इदं काव्यम् अर्थचित्रकाव्यस्य उदाहरणं सम्पद्यते। अस्तु, अनेनैव प्रमेयप्रतिपादनेन काव्यप्रकाशस्य प्रथमः उल्लासः पूर्णः भवति। इदानीं द्वितीये उल्लासे अस्माकं पाठः प्रवर्तते। अस्तु, इदानीं काव्यस्वरूप प्रत्यायकवाक्ये आचार्यः लक्षणे विशेष्यतया उक्तयोः शब्दार्थयोः स्वरूपम् अर्थयोः अत्र अभिधित्सति। अस्तु, यद्यपि तदस्ति यत् विशिष्टज्ञाने विशेषणज्ञानं कारणं भवति, अतः तादृशविशिष्टशब्दार्थयोः ज्ञानं तावत् न भवितुम् अर्हति यावत् तत्र विशेषणीभूतानां दोषाणाम् अलङ्काराणां गुणानां च ज्ञानं न भवति। परन्तु आचार्यः तत्र प्रतिज्ञां करोति यत् दोषगुणालङ्काराः यतो हि तेषां महान् विस्तारः अस्ति इति कृत्वा ते यद्यपि विशेषणीभूताः सन्ति तथापि तेषां निरूपणं वयम् अस्य ग्रन्थस्य अन्तिमे भागे करिष्यामः। इदानीं सामान्येन अर्थात् विशिष्टशब्दार्थयोस्तु न, परन्तु सामान्यशब्दार्थयोः निरूपणम् अत्र क्रियते। यद्यपि विशिष्टशब्दार्थयोः निरूपणे तु तद्विशेषणीभूतस्य अर्थस्य ज्ञानम् आवश्यकं, परन्तु सामान्यशब्दार्थयोः ज्ञाने तु न तेषां विशेषणानां ज्ञानम् आवश्यकम्। अतः सामान्यशब्दार्थयोः स्वरूपम् अविधातुम् इत उपक्रमते ग्रन्थकारः। अस्तु, तो क्रमेण शब्दार्थयोः स्वरूपमाह इयम् अस्ति अवतरणिका। अस्तु, अत्र कः विषयः अस्ति प्रस्तूयमानः तस्य परिचयम् आचार्यः ददाति। अत्र अस्मिन् उल्लासे शब्दार्थविषयिणी मीमांसा अस्माकं कर्तव्या अस्ति। तदङ्गत्वेन शब्दे ये व्यापाराः सन्ति, त्रयः व्यापाराः, तेषां निरूपणं, पुनश्च तदङ्गत्वेनैव तेषु व्यापारेषु अन्यतमस्य व्यञ्जनाव्यापारस्यापि अन्ते निरूपणं करिष्यामः। अस्तु, एतत् सर्वं ज्ञातव्यं भवति। मुख्यविषयः द्वितीयोल्लासस्य अस्ति शब्दार्थयोर्निरूपणम्। अस्तु, तदेव आदौ प्रतिज्ञां करोति। क्रमेण शब्दार्थयोः स्वरूपमाह। आदौ शब्दस्य स्वरूपं, पुनः अर्थस्य स्वरूपम् अविधत्ते। अस्तु, तर्हि अत्र शब्दाः कियन्तः सन्ति तथा उच्यते स्यात् वाचको लाक्षणिकः शब्दोऽत्र व्यञ्जकस्त्रिधा। अस्तु, इदानीं किमस्ति, स्वरूपाभिधानं संस्कृतवाङ्मये यद्भवति कस्यापि प्रमेयस्य, वस्तुतः अत्र प्रश्नः कदाचित् भवति पाठकानां मनसि, अयि भोः आचार्यः प्रतिजानीते यत् अहं स्वरूपं कथयामि, स्वरूपम् अविदधे, पुनस्तत्र साक्षात् काव्ये ये शब्दाः भवन्ति तेषां नाम्ना केवलं ग्रहणं करोति, तो नाम्ना ग्रहणमेव तेषां स्वरूपाविधानं वा इति प्रश्नः सहजः भवति। तो तत्र समाधेयं यत् संस्कृतवाङ्मये कुत्रापि कस्यापि प्रमेयस्य स्वरूपाविधानं यदा भवति तदा तत्र त्रीणि सोपानानि सन्ति। उद्देशः, लक्षणं, परीक्षा च। तो आदौ किं भवति, अविधित्सितस्य प्रमेयस्य उद्देशः भवति, अर्थात् नाममात्रेण वस्तुसङ्कीर्तनम् उद्देशः। अस्तु, तो यः पदार्थः अविधित्सितः तस्य नाम्ना ग्रहणं करोति ग्रन्थकारः। यथा अत्र आचार्यमम्मटः वाचकः, लाक्षणिकः, व्यञ्जकः इति त्रयाणामपि शब्दानां नाम्ना उपदेशं करोति। अतः अयमस्ति उद्देशः
उद्देशात् परम् एतेषां त्रयाणां शब्दानां तत्तत् स्थाने लक्षणं विधास्यति। ततश्च लक्षितस्य लक्षणं समन्वेति न वा इति विचारः यः भवति सः विचारः परीक्षा इति उच्यते। ततः परीक्षां करिष्यति। अतः अयं यः प्रश्नः उपतिष्ठति साक्षात् पाठकस्य मनसि यत् कथं स्वरूपम् अविधातुं प्रतिज्ञातः प्रतिजानन् आचार्यः केवलं नाम्ना उपदेशं करोति प्रमेयस्य। एवं नास्ति, आदौ नाम्ना उपदेशः ततः लक्षणं ततः परीक्षा च इति प्रमेयप्रतिपादनस्य कश्चित् विधिरस्ति। तेनैव विधिना अत्र आचार्यमम्मटः गच्छति इति न दोषाय। अस्तु। हम्म। तो स्याद्वाचको लाक्षणिकः शब्दोत्र व्यञ्जकस्त्रिधा। अत्र नाम अस्मिन् काव्ये शब्दः त्रिविधो भवति। तत्र वाचकः शब्दः, लाक्षणिकः शब्दः, व्यञ्जकः शब्दः आहत्य त्रयः शब्दाः सम्पद्यन्ते। अयमेव अर्थः अस्य वाक्यस्य। तो अत्र शब्दस्य कः अर्थः? अत्र नाम संसारे वा कस्मिंश्चित् शास्त्रविशेषे वा। तो आचार्यमम्मटः परामृशति अत्र इति शब्दस्य अर्थः काव्ये, न तु यत्र काव्ये। कुत्रापि। अस्तु। हम्म। पुनः या जिज्ञासा भवति खलु, किमर्थं केवलं नाम्ना उपदेशं करोति न तु लक्षणादिकं करोति, तो एनां जिज्ञासां समाधातु कामः आचार्यः लिखति येषां स्वरूपं वक्ष्यते। हाँ? इन तीनों उद्दिष्ट शब्दों का हम स्वरूप कहेंगे। अस्तु। तो मया येषां स्वरूपं वक्ष्यते। अस्तु। इदानीं यथा शब्दस्य उद्देशः कृतः तथैव अर्थस्यापि उद्देशः भवति। वाच्यादयस्तदर्थाः स्युः। तेषाम् अर्थाः तदर्थाः। तेषां केषां? तो अत्र शब्दानां। शब्दानां, यतोहि पूर्ववाक्ये शब्द शब्दः एव शब्द एव अस्माकं बुद्धिस्थः अर्थः अस्ति। अतः अत्र प्रयुक्तेन तदिति सर्वनामपदेन तस्यैव बुद्धिस्थस्य शब्दस्य ग्रहणं भवति। तेषाम् अर्थात् त्रयाणां शब्दानाम् अर्थाः वाच्यादयः स्युः, वाच्यादयः भवन्ति। आदिशब्दस्य कः अर्थः? तो वाच्य लक्ष्य व्यङ्ग्याः। आदिशब्दस्य अर्थः लक्ष्य व्यङ्ग्यौ। अस्तु। हम्म। तो क्रमेण क्रमेण इति शब्दस्य तत्र महती उपयोगिता अस्ति। क्रमेण इति शब्दम् अवश्यं भवन्तः जानीयुः। तो यत्र कुत्रापि भवन्तः नाम योगं कर्तुं न प्रभवन्ति। यत् वाचकस्य शब्दस्य लक्ष्यार्थः भवतु, व्यञ्जकस्य शब्दस्य वाच्यार्थः भवतु इति नास्ति। तो येन क्रमेण शब्दाः उद्दिष्टाः तेनैव क्रमेण तेषाम् अर्थाः भवन्ति। तो वाचकस्य शब्दस्य अर्थः भवति वाच्यार्थः, लाक्षणिकस्य शब्दस्य अर्थो भवति लक्ष्यार्थः, तथैव व्यञ्जकस्य शब्दस्य अर्थो भवति व्यङ्ग्यार्थः। अस्तु। अयमस्ति हम्म। शब्दार्थयोः उद्देशः। अस्तु। हम्म। तदा अग्रे गच्छामः। तात्पर्यार्थोऽपि केषुचित्। केचन आचार्याः तथा सन्ति न ते आलङ्कारिकाः अपि तु मीमांसकाः, ये खलु हम्म। चतुर्थमपि अर्थम् आमनन्ति। त्रयः अर्थाः तु अस्माकं सन्ति एव, परन्तु तेषां मते कश्चन अपरोऽप्यर्थः भवति। तस्य नाम अस्ति तात्पर्यार्थः। अस्तु। कोऽयं तात्पर्यार्थः यस्य ज्ञानं तेषां मते भवति, मीमांसकानां मते। अस्तु। तो केषुचित् हम्म।
केषुचित् अर्थात् केषाञ्चन आचार्याणां वादेषु अयं तात्पर्यार्थोऽपि भवति। तो इदं जानीयुः भवन्तः, मीमांसा शास्त्रे जैमिनी मुनिः सूत्रं सूत्रग्रन्थं चकार खलु। ततः शबरमुनिः तत्र भाष्यं साबर भाष्य। साबरभाष्यं यदस्ति तत् कृतवान्। तत्र भाष्यस्य वृत्तयः तिस्रः भवन्ति। एका तत्र अस्ति आचार्यकुमारिलभट्टस्य, एका अपरा वृत्तिरस्ति तत्र भाष्ये आचार्य प्रभाकरमिश्रस्य, एका तृतीया च अस्ति मुरारिमिश्रस्य, मुरारेस्तृतीया पन्थाः। एवं तत्र भाष्यकृतां वृत्तिमादाय त्रयः तत्र मार्गाः मीमांसादर्शने प्रवर्तिताः इति दार्शनिकानां मतिरस्ति। मीमांसा दर्शन में 3 मार्ग प्रशस्त हुए। साबर भाष्य के ऊपर जो वृत्ति लिखी गई ना, उस वृत्ति को लेकर के 3 मार्ग हुए। तत्र तत्तत् मतानुयायिनः ये मीमांसकाः अभूवन्, यथा आचार्य कुमारिलभट्टस्य वृत्तेः प्रामाण्यं ये अङ्गीकुर्वन्ति ते भाट्टाः मीमांसकाः विपदिश्यन्ते। ये च प्रभाकरमिश्रस्य वृत्तेः प्रामाण्यम् अङ्गीकुर्वन्ति ते प्राभाकराः मीमांसकाः। ये च मुरारिमिश्रस्य ते मुरारेः मार्गानुयायिनः मीमांसकाः इति त्रिधा मीमांसकानां व्यवहारः भवति। अस्तु। तो तत्र कुमारिलभट्टस्य मते ये श्रद्धां भजन्ते तादृशानां भाट्टमीमांसकानां मते अयं तात्पर्यार्थः उल्लसति। अस्तु। तस्य किं स्वरूपं तात्पर्यार्थस्य? इदमेतावता ज्ञातं यत् भाट्टमीमांसकानां मते तात्पर्यार्थः कश्चित् भवति। अस्तु। अयं प्रश्नः बहुधा परीक्षासु, प्रतियोगी परीक्षासु आयाति। बहुधा तत्र साक्षात्कारे यदा वयं गच्छामः तदा प्रसिद्धवादद्वयमस्ति मीमांसाशास्त्रे। अविहितान्वयवादः, अन्विताविधानवादः। अनयोः वादयोः अपि प्रश्नाः भवन्ति। अतः अयं यः ग्रन्थांशः अस्ति काव्यप्रकाशस्य, सः सावधानं भवद्भिः श्रोतव्यः। अस्तु। तो अयं यः अस्ति तात्पर्यार्थः, सः भाट्टमीमांसकानां नये स्वीकृतो भवति। एतेषामेव वादः उच्यते अविहितान्वयवादः। अस्तु। इदानीम् अविहितान्वयवादः कः अस्ति, तस्य चर्चां वयम् अनन्तरं करिष्यामः। आदौ अत्र वृत्तिशास्त्रं प्रतिपदं पठामः। आकांक्षा योग्यता सन्निधि वसात् वक्ष्यमाणस्वरूपाणां पदार्थानाम्। एकस्मिन् वाक्ये अनेके पदार्थाः भवन्ति। तत्र प्रत्येकं पदार्थस्य तदन्येन पदार्थेन सह कश्चित् सम्बन्धो भवति। तदा एव तैः पदार्थैः कश्चन अन्वितः अर्थः वाक्यार्थरूपेण उल्लसितो भवति इति नियमः। यथा रामः गृहं गच्छति इत्यत्र रामशब्दस्य एकः अर्थः, ग्रामशब्दस्य अथवा गृहशब्दस्य एकः अर्थः, क्रियापदस्य च गच्छति इति पदस्य एकः अर्थः। एतेषाम् अर्थानां परस्परसम्बन्धो भवति, अन्वयो भवति। तदा तेन अन्वयेन उपपन्नः यः अर्थो भवति स एव वाक्यार्थः उच्यते। तदेव मुख्यं भवति। वाक्यार्थे एव मुख्यः भवति। सः वाक्यार्थः कथम् आयाति? तत्र उच्यते पदार्थानां
परस्पर समन्वये आकांक्षा सन्निधि योग्यता च कारणं भवति। इदम् इदानीम् आकांक्षा का अस्ति, सन्निधिः कः अस्ति, योग्यता का अस्ति इति साहित्यदर्पणस्य द्वितीयपरिच्छेदे भवन्तः ज्ञातुं शक्नुवन्ति। तत्र वाक्यलक्षणे आकांक्षा योग्यता सन्निधेः सम्यक् स्वरूपं प्रत्यपादि विश्वनाथाचार्येण। अस्तु, तो एवं आकांक्षायाः कारणात्, सन्निधेः कारणात्, योग्यतायाः कारणात् यत्र पदार्थानां परस्पर समन्वयो भवति, किं भूतानां पदार्थानां, तो कहते हैं कि वक्ष्यमाण स्वरूपाणां। एतावता पदार्थस्य स्वरूपम् अस्माभिः न उक्तं। कः वाच्यः भवति? पदार्थः त्रिविधो भवितुमर्हति खलु, वाच्यरूपः, लक्ष्यरूपः, व्यङ्ग्यरूपश्च। व्यङ्ग्यरूपः। एतावता तेषां पदार्थानां स्वरूपं न अविहितं मम्मटाचार्येण। अतः लृटः प्रयोगं करोति। लृटः सद्वा इति सूत्रमस्ति, तेन सानच् प्रत्ययस्य योगे, क्षत्रि प्रत्ययस्य योगे च लृट् लकारस्य ये प्रत्ययाः सन्ति तेषां प्रयोगो भवति। अस्तु, तो वक्ष्यमाण है ना, अर्थात अभी जो कहे जाने वाले हैं, अभी कहे नहीं गए हैं, उच्यमान भी नहीं बोल रहे हैं, अभी कहे जा रहे हैं ऐसा भी नहीं। अभी जो कहे जाने वाले हैं ऐसे जो पदार्थ हैं, उन पदार्थों के परस्पर समन्वय करने पर, अस्तु, तेषां पदार्थानां परस्पर समन्वये एकः विलक्षणो अर्थः उत्पद्यते, तस्य नाम अस्ति तात्पर्यार्थः। अस्तु, एतावता एव अलम् अद्यतनपाठेन। पुनः अस्यैव विषयस्य आगामिनि पाठे विस्तारः अस्माभिः करिष्यते। अस्तु, धन्यवादस्तावत्।